जय श्री राधा कृष्ण। जिन्हें शिव के ये 100 नाम सुनने का अवसर मिला है, वे नहीं जानते कि उनके कितने जन्मों के पुण्य आज जाग उठे हैं। इस स्तोत्र को अधूरा छोड़ देना स्वयं शिव की कृपा को बीच रास्ते से लौटा देने जैसा है। कहते हैं, जिस घर में शिव का नाम गूंज जाए वहां काल भी द्वार पर रुक जाता है। यह कोई साधारण स्तुति नहीं है, यह स्कंद पुराण से प्रकट शतनाम शिव स्तोत्र है, जहां भगवान शिव स्वयं अपने 100 दिव्य नामों में प्रकट होते हैं। वसंत ऋतु में जब प्रकृति स्वयं शिव तत्व में प्रवेश करती है, पंचमी से महाशिवरात्रि के बीच यदि आप इस स्तोत्र का श्रवण प्रारंभ करते हैं तो यह केवल सुनना नहीं रहता, यह शिव को जीवन में अनुभव करने की साधना बन जाता है। ऐसे रहस्यमय दिव्य और गुप्त स्तुतियां आप तक पहुंचाना ही इस चैनल का उद्देश्य है, इसीलिए इस चैनल को सब्सक्राइब अवश्य कीजिएगा, वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में शिवाय नमः कमेंट कर अपनी उपस्थिति दर्ज करें। ऐसे दिव्य और रहस्यमय स्तोत्र अपने संबंधी जनों से शेयर अवश्य करें। आइए सुनते हैं शतनाम शिव स्तोत्रम। ओम अथ शतनाम शिव स्तोत्रम। प्रदक्षिण नमस्कारैः पूजनीयः सदाशिवः, नाम्नांशतेन रुद्रोऽसौ स्तवनीयो यथाविधि। नमो रुद्राय भीमाय नीलकण्ठाय वेधसे, कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषध्वजाय सोमाय नीलकण्ठाय वै नमः। दिगम्बराय भर्गाय उमाकान्त कपर्दिने, तपोमयाय व्याप्ताय शिपिविष्टाय वै नमः। व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। त्रिपुरान्तकसिंहाय शार्दूलोग्ररवाय च, मीनाय मीननाथाय सिद्धाय परमेष्ठिने, कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय परमात्मने, वेदाय वेदबीजाय देवगुह्याय वै नमः। दीर्घाय दीर्घदीर्घाय दीर्घार्घाय महाय च, नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरविनाशाय ह्यन्धकासुरभेदिने, नीललोहितशुक्लाय चण्डमुण्डप्रियाय च, भक्तिप्रियाय देवाय ज्ञानज्ञानाव्ययाय च, महेशाय नमस्तुभ्यं महादेव हराय च। त्रिनेत्राय त्रिवेदाय वेदाङ्गाय नमो नमः। अर्थाय अर्थरूपाय परमार्थाय वै नमः। विश्वरूपाय विश्वाय विश्वनाथाय वै नमः। शङ्कराय च कालाय कालावयवरूपिणे, अरूपाय च सूक्ष्माय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने तुभ्यं नमस्ते कृत्तिवाससे, शशाङ्कशेखरायैव रुद्रविश्वाश्रयाय च, दुर्गाय दुर्गसाराय दुर्गावयवसाक्षिणे, लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रणवरूपाय प्रणवार्थाय वै नमः। नमो नमः कारणकारणाय ते, मृत्युञ्जयायात्मभवस्वरूपिणे, त्र्यम्बकायास्यतकण्ठभर्ग गौरीपते सकलमङ्गलहेतवे नमः। प्रदक्षिणनमस्कारैः पूजनीयः सदाशिवः, नाम्नांशतेन रुद्रोऽसौ स्तवनीयो यथाविधि। नमो रुद्राय भीमाय नीलकण्ठाय वेधसे, कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषध्वजाय सोमाय नीलकण्ठाय वै नमः। दिगम्बराय भर्गाय उमाकान्तकपर्दिने, तपोमयाय व्याप्ताय। शिपिविष्टाय वै नमः। व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। त्रिपुरान्तकसिंहाय शार्दूलोग्ररवाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने। कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय परमात्मने। वेदाय वेदबीजाय देवगुह्याय वै नमः। दीर्घाय दीर्घदीर्घाय दीर्घार्घाय महाय च नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरविनाशाय ह्यन्धकासुरभेदिने। नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञानज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेव हराय च। त्रिनेत्राय त्रिवेदाय वेदाङ्गाय नमो नमः। अर्थाय अर्थरूपाय परमार्थाय वै नमः। विश्वरूपाय विश्वाय विश्वनाथाय वै नमः। शङ्कराय च कालाय कालावयवरूपिणे। अरूपाय च सूक्ष्माय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने तुभ्यं नमस्ते कृत्तिवाससे। शशाङ्कशेखरायैव रुद्रविश्वाश्रयाय च दुर्गाय दुर्गसाराय दुर्गावयवसाक्षिणे। लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रणवरूपाय प्रणवार्थाय वै नमः। नमो नमः कारणकारणाय ते मृत्युञ्जयायात्मभवस्वरूपिणे। त्र्यम्बकायास्यतकण्ठभर्ग गौरीपते सकलमङ्गलहेतवे नमः। प्रदक्षिणनमस्कारैः पूजनीयः सदाशिवः। नाम्नांशतेन रुद्रोऽसौ स्तवनीयो यथाविधि। नमो रुद्राय भीमाय नीलकण्ठाय वेधसे। कपर्दिने सुरेशाय व्योमकेशाय वै नमः। वृषध्वजाय सोमाय नीलकण्ठाय वै नमः। दिगम्बराय भर्गाय उमाकान्तकपर्दिने। तपोमयाय व्याप्ताय शिपिविष्टाय वै नमः। व्यालप्रियाय व्यालाय व्यालानां पतये नमः। महीधराय व्याघ्राय पशूनां पतये नमः। त्रिपुरान्तकसिंहाय शार्दूलोग्ररवाय च मीनाय मीननाथाय सिद्धाय परमेष्ठिने। कामान्तकाय बुद्धाय बुद्धीनां पतये नमः। कपोताय विशिष्टाय शिष्टाय परमात्मने। वेदाय वेदबीजाय देवगुह्याय वै नमः। दीर्घाय दीर्घदीर्घाय दीर्घार्घाय महाय च नमो जगत्प्रतिष्ठाय व्योमरूपाय वै नमः। गजासुरविनाशाय ह्यन्धकासुरभेदिने। नीललोहितशुक्लाय चण्डमुण्डप्रियाय च भक्तिप्रियाय देवाय ज्ञानज्ञानाव्ययाय च महेशाय नमस्तुभ्यं महादेव हराय च। त्रिनेत्राय त्रिवेदाय वेदाङ्गाय नमो नमः। अर्थाय अर्थरूपाय परमार्थाय वै नमः। विश्वरूपाय विश्वाय विश्वनाथाय वै नमः। शङ्कराय च कालाय कालावयवरूपिणे। अरूपाय च सूक्ष्माय सूक्ष्मसूक्ष्माय वै नमः। श्मशानवासिने तुभ्यं नमस्ते कृत्तिवाससे शशाङ्कशेखरायैव रुद्रविश्वाश्रयाय च दुर्गाय दुर्गसाराय दुर्गावयवसाक्षिणे लिङ्गरूपाय लिङ्गाय लिङ्गानां पतये नमः। नमः प्रणवरूपाय प्रणवार्थाय वै नमः। नमो नमः कारणकारणाय ते मृत्युञ्जयायात्मभवस्वरूपिणे त्र्यम्बकायास्यतकण्ठभर्ग गौरीपते सकलमङ्गलहेतवे नमः। ॐ श्रीस्कन्दपुराणे शतनाम शिवस्तोत्रम्।